संस्कृत मातरम् स्वस्ति श्री शुभकृत नाम संवत्सरस्य श्रावण शुक्ल पूर्णिमायाः शुक्रवासरस्य तदनु द्वाविंशत्युत्तर द्विसहस्रतम वर्षस्य ऑगस्ट द्वादश दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। संप्रति वार्ताः श्रूयन्ताम् प्रवाचिका अनन्या कनिगलपुला, वार्ता संपादकः सामल मोहनः। सर्वेभ्यः संस्कृत वार्ता वीक्षकेभ्यः संस्कृत भारती संस्कृत नित्य वार्ता समाहारस्य पक्षतः श्रावण पूर्णिमायाः संस्कृत दिवसोत्सवस्य हयग्रीव जयन्त्याः च हार्दाः शुभाशयाः। अद्यतन वार्ताः। अमेरिकायाः न्यूयॉर्क नगरे कॉन्सुलेट जनरल ऑफ इंडिया इंडो अमेरिकन काउंसिल अनयोः द्वयोः संस्थयोः द्वारा भारतस्य पञ्चसप्ततितम स्वतंत्रतायाः अमृत महोत्सवम् वैभवेन प्रचलति। अस्मिन् अवसरे आगामी पञ्चदश दिनांके भारतीयाः विविध सांस्कृतिक कार्यक्रमान् संचालयिष्यन्ति। अद्य श्रावण पूर्णिमायाः अवसरे भारत प्रजाः रक्षाबंधन महोत्सवम् हयग्रीव जयंतीम् संस्कृत दिवसोत्सवम् च उत्साहेन समाचरन्ति। भारते एतस्य पर्वदिनस्य आचरणं पुराणकालादेव प्रचलति। देवदानवानां युद्धे देवानां विजयार्थं शचीदेवी इन्द्राय धर्मरक्षां अस्मिन् दिने एव बद्धवती आसीत्। वेदानां उद्धारकः हयग्रीवस्वामी अस्मिन् दिने जन्म प्राप्तवान्। तथैव बहुभ्यः वर्षेभ्यः संस्कृतविद्वान् सह अस्मिन् दिने एव संस्कृत दिवसोत्सवं समाचरन्ति। संस्कृत दिवसोत्सवस्य अवसरे संस्कृत भारती गत द्वाविंशति वर्षेभ्यः संस्कृत भाषायाः प्रचार प्रसाराय संस्कृत सप्ताह कार्यक्रमान् आचरन्ती अस्ति। भारतस्य राजधान्यां देहल्यां राष्ट्रपति भवने राष्ट्रपतिनः द्रौपदी मुर्मू महोदयायाः समक्षे श्रीमान् जगदीप धनकर महोदयः ह्यः चतुर्दशः उपराष्ट्रपति रूपेण प्रमाणस्वीकारं कृतवान्। अस्मिन् कार्यक्रमे अस्माकं देशस्य भूतपूर्व राष्ट्रपतिः श्रीमान् रामनाथ कोविंद महोदयः, भूतपूर्व उपराष्ट्रपतिः श्रीमान् वेंकैया नायडू महोदयः, प्रधानी मोदी महोदयः, अन्ये च केंद्र मंत्रिणः भागं गृहीतवन्तः इति। भारतस्य पञ्चसप्ततितम स्वतंत्रतायाः अमृत महोत्सवम् अभिलक्ष्य महाराष्ट्र राज्यस्य औरंगाबाद जनपदे ह्यः षोडश सहस्र विद्यार्थिनः एकत्र एव स्थित्वा त्रिवर्ण पताकाः धृत्वा राष्ट्रीय गीतम् एकवारं गीतवन्तः। आंध्र प्रदेशस्य अनंतपुरम नगरे विधानसभा सदस्यः वै वेंकटरामरेड्डी महोदयः ह्यः वाईएसआर वाईवीआर नामना सर्वकारीय भोजनशालां प्रारब्धवान्। अस्यां भोजनशालायां प्रजाभ्यः केवलं 6 रूप्यकैः एव प्रतिदिनं 500 जनेभ्यः उदरपूर्णं भोजनं प्रदास्यते इति। तेलंगाणायाः संस्कृतभारती भाग्यनगरस्य विविध प्रदेशेषु संस्कृतदिनोत्सव कार्यक्रमान् चालयन्ती अस्ति। संस्कृतसप्ताह महोत्सवस्य अवसरे परह्यः मल्लिकार्जुनगिरि प्रदेशे सुदीक्षा पाठशालायां, नागारं प्रदेशे श्री वैष्णवी कलाशालायां च कार्यकर्तारः संस्कृतदिवसोत्सवं वैभवे
क्रमेण सञ्चालितवन्तः। तथैव संस्कृतसप्ताहस्य अवसरे अन्तर्जालमाध्यमेन सञ्चालिते संस्कृतदिवसोत्सवे कार्यक्रमे ह्यः छात्राः विविधप्रदर्शनानि कृतवन्तः। अस्मिन् कार्यक्रमे मुख्यातिथिरूपेण भूतपूर्वः डीजीपी अरविन्दरावु महोदयः भागं गृहीत्वा छात्रान् उद्बोधितवान् आसीत् इति वार्ताः अद्यतनं सुभाषितम्। अभक्ष्य परिहारं च संसर्गश्चाप्यनिन्दितैः स्वधर्मे च व्यवस्थानं शौचमेतत् प्रकीर्तितम्। भावः अभक्ष्यपदार्थानां तामसपदार्थानां च त्यागः, उत्तमजनैः सह सहवासः, स्वधर्मे परिनिष्ठा इत्यादयः त्रयः अपि शौचमित्येवं कथ्यते इति।